श्री गणेशाय नमः। अथ श्री पंचमुखी हनुमत् कवचम्। अस्य श्री पंचमुखी हनुमत् कवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, श्री हनुमान देवता, राम बीजं, मम शक्तिः, चन्द्रः कीलकम्। ॐ रौं कवचाय हुं, रौं अस्त्राय फट्। ॐ हरिमर्कट मर्कटाय स्वाहा। ॐ नमो भगवती पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहरणाय स्वाहा। ॐ नमो भगवती पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवती पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पंचमुखी हनुमत् कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्रीरामचन्द्रो देवता, सीता इति बीजं, हनुमानिति शक्तिः, हनुमत्प्रीत्यर्थे जपे विनियोगः। पुनर्हनुमानिति बीजम्, ॐ वायुपुत्राय इति शक्तिः, अञ्जनासुतायेति कीलकम्, श्रीरामचन्द्रवरप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अञ्जनासुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ सीताशोकनिवारणाय करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वषट्। ॐ पंचमुखी हनुमते अस्त्राय फट्। ॐ पंचमुखी हनुमते स्वाहा इति दिग्बन्धः। ध्यानं वन्दे वानरनारसिंह खगराट क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिं हलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरिदहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनाय मितविक्रमाय सूर्यबिम्बफल सेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकविशयन प्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय। सीता सहित रामचंद्र वर प्रसादाय षट प्रयोगागम पंचमुखी हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय स्वाहा। ॐ हरिमर्कट मर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कट मर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कट मर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कट मर्कटाय ठं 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 स्तंभनाय स्वाहा। ॐ हरिमर्कट मर्कटाय डं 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 आकर्षणाय सकल संपत्कराय पंचमुखी वीर हनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते परयंत्रतंत्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं प्णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं सं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकनी डाकनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठे नित्यं सर्वमत्यवशङ्करं पञ्चवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तु पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वेश्वरप्रदायकं दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदम्। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। अस्य श्री पंचमुखी हनुमत् कवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री हनुमान देवता राम बीजं मम शक्तिः चन्द्रः कीलकम्। ॐ रौं कवचाय हुं रौं अस्त्राय फट्। ॐ हरिमर्कट मर्कटाय स्वाहा। ॐ नमो भगवती पंचवदनाय पूर्वकपिमुखाय सकलशत्रुसंहरणाय स्वाहा। ॐ नमो भगवती पंचवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पंचवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवती पंचवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पंचमुखी हनुमत् कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः श्रीरामचन्द्रो देवता सीता इति बीजं हनुमानिति शक्तिः हनुमत् प्रीत्यर्थे जपे विनियोगः। पुनर्हनुमानिति बीजं ॐ वायुपुत्राय इति शक्तिः अञ्जनासुतायेति कीलकं श्रीरामचन्द्रवरप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अञ्जनासुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ सीताशोकनिवारणाय करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वषट्। ॐ पंचमुखी हनुमते अस्त्राय फट्। ॐ पंचमुखी हनुमते स्वाहा इति दिग्बन्धः। ध्यानं वन्दे वानरनारसिंह खगराट क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरिदहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनाय मितविक्रमाय सूर्यबिम्बफल सेवाधिष्ठित पराक्रमाय संजीवन्या अंगद लक्ष्मण महाकविशयन प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीता सहित रामचंद्र वरप्रसादाय। षट्प्रयोगागम पंचमुखी हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तंभनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते परयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं प्लं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं सं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकनी डाकनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठे नित्यं सर्वमत्यवशङ्करं पञ्चवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तु पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदं अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वेश्वरप्रदायकं दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। अस्य श्री पञ्चमुखी हनुमत् कवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री हनुमान देवता राम बीजं मम शक्तिः चन्द्रः कीलकम्। ॐ रौं कवचाय हुं रौं अस्त्राय फट्। ॐ हरिमर्कट मर्कटाय स्वाहा। ॐ नमो भगवती पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहरणाय स्वाहा। ॐ नमो भगवती पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः श्रीरामचन्द्रो देवता सीता इति बीजं हनुमानिति शक्तिः हनुमत्प्रीत्यर्थे जपे विनियोगः। पुनर्हनुमानिति बीजम् ॐ वायुपुत्राय इति शक्तिः अञ्जनासुताय इति कीलकं श्रीरामचन्द्रवरप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अञ्जनासुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ सीताशोकनिवारणाय करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वषट्। ॐ पञ्चमुखी हनुमते अस्त्राय फट्। ॐ पञ्चमुखी हनुमते स्वाहा इति दिग्बन्धः। ध्यानं वन्दे वानरनारसिंह खगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिं हलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरिदहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनाय मितविक्रमाय सूर्यबिम्बफल सेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकविशयन प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचन्द्र वरप्रसादाय षट्प्रयोगागम। पंचमुखी हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तंभनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते परयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं प्लं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं सं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकनी डाकनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठे नित्यं सर्वमत्यवशङ्करं पञ्चवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तु पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वेश्वरप्रदायकं दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। अस्य श्री पञ्चमुखी हनुमत् कवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री हनुमान देवता राम बीजं मम शक्तिः चन्द्रः कीलकम्। ॐ रौं कवचाय हुं रौं अस्त्राय फट्। ॐ हरिमर्कट मर्कटाय स्वाहा। ॐ नमो भगवती पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहरणाय स्वाहा। ॐ नमो भगवती पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवती पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः श्रीरामचन्द्रो देवता सीता इति बीजं हनुमानिति शक्तिः हनुमत्प्रीत्यर्थे जपे विनियोगः। पुनर्हनुमानिति बीजं ॐ वायुपुत्राय इति शक्तिः अञ्जनासुतायेति कीलकं श्रीरामचन्द्रवरप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अञ्जनासुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ सीताशोकनिवारणाय करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वषट्। ॐ पञ्चमुखी हनुमते अस्त्राय फट्। ॐ पञ्चमुखी हनुमते स्वाहा इति दिग्बन्धः। ध्यानं वन्दे वानरनारसिंह खगराट् क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिं हलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरिदहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनाय मितविक्रमाय सूर्यबिम्बफल सेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकविशयन प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचंद्र वरप्रसादाय षट्प्रयोगागम पंचमुखी हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तंभनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते परयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं प्लं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं सं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकनी डाकनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठे नित्यं सर्वमत्यवशङ्करं पञ्चवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तु पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वेश्वरप्रदायकं दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। अस्य श्री पंचमुखी हनुमत् कवचस्तोत्रमन्त्रस्य। ब्रह्मा ऋषिः गायत्री छन्दः श्री हनुमान देवता राम बीजं मम शक्तिः चन्द्रः कीलकम्। ॐ रौं कवचाय हुं रौं अस्त्राय फट्। ॐ हरिमर्कट मर्कटाय स्वाहा। ॐ नमो भगवती पंचवदनाय पूर्वकपिमुखाय सकलशत्रुसंहरणाय स्वाहा। ॐ नमो भगवती पंचवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पंचवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवती पंचवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पंचमुखी हनुमत्कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः श्रीरामचन्द्रो देवता सीता इति बीजं हनुमानिति शक्तिः हनुमत्प्रीत्यर्थे जपे विनियोगः। पुनर्हनुमानिति बीजं ॐ वायुपुत्राय इति शक्तिः अञ्जनासुताय इति कीलकं श्रीरामचन्द्रवरप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अञ्जनासुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ सीताशोकनिवारणाय करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वषट्। ॐ पंचमुखी हनुमते अस्त्राय फट्। ॐ पंचमुखी हनुमते स्वाहा इति दिग्बन्धः। ध्यानं वन्दे वानरनारसिंह खगराट क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिं हलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरिदहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनाय मितविक्रमाय सूर्यबिम्बफल सेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकविशयन प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचंद्र वरप्रसादाय षट्प्रयोगागम पंचमुखी हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय स्वाहा। ॐ वं हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तंभनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते परयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं प्णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं सं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकनी डाकनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठे नित्यं सर्वमत्यवशङ्करं पञ्चवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तु पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वेश्वरप्रदायकं दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। अस्य श्री पंचमुखी हनुमत् कवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, श्री हनुमान देवता राम बीजं मम शक्तिः चन्द्रः कीलकम्। ॐ रौं कवचाय हुं रौं अस्त्राय फट्। ॐ हरिमर्कट मर्कटाय स्वाहा। ॐ नमो भगवती पंचवदनाय पूर्वकपिमुखाय सकलशत्रुसंहरणाय स्वाहा। ॐ नमो भगवती पंचवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पंचवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवती पंचवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पंचवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पंचमुखी हनुमत्कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः श्रीरामचन्द्रो देवता सीता इति बीजं हनुमानिति शक्तिः हनुमत्प्रीत्यर्थे जपे विनियोगः। पुनर्हनुमानिति बीजं ॐ वायुपुत्राय इति शक्तिः अञ्जनासुतायेति कीलकं श्रीरामचन्द्रवरप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ अञ्जनासुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ सीताशोकनिवारणाय करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वषट्। ॐ पंचमुखी हनुमते अस्त्राय फट्। ॐ पंचमुखी हनुमते स्वाहा इति दिग्बन्धः। ध्यानं वन्दे वानरनारसिंह खगराट क्रोडास्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिं हलं खड्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरिदहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनाय मितविक्रमाय सूर्यबिम्बफल सेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकविशयन प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचंद्र वरप्रसादाय षट्प्रयोगागम पंचमुखी हनुमन मंत्र जपे विनियोगः। ॐ हरिमर्कट मर्कटाय स्वाहा। ॐ हरिमर्कट मर्कटाय वं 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 वं। वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तंभनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते परयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं प्णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं सं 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 हं सं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकनी डाकनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठते नित्यं सर्वसम्पत्करं परं चतुर्वारं पठे नित्यं सर्वमत्यवशङ्करं पञ्चवारं पठे नित्यं सर्वरोगनिवारणं षड्वारं तु पठे नित्यं सर्वदेववशीकरं सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं नववारं पठे नित्यं सर्वेश्वरप्रदायकं दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदं तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्।